अथ 26 सर्गः। ततः शोकाभिसन्तप्तम् सुग्रीवम् क्लिन्नवाससम् शाखामृगमहामात्राः परिवार्योपतस्थिरे अभिगम्य महाबाहुम् राममक्लिष्टकारिणम् स्थिताः प्राञ्जलयः सर्वे पितामहमिवर्षयः। ततः काञ्चन शैलाभस्तरुणार्कनिभाननः अब्रवीत् प्राञ्जलिर्वाक्यम् हनूमान् मारुतात्मजः भवत्प्रसादात् काकुत्स्थपितृपैतामहम् महत् वानराणाम् सुदंष्ट्राणाम् सम्पन्नबलशालिनाम् महात्मनाम् सुदुष्प्रापम् प्राप्तम् राज्यमिदम् प्रभो भवता समनुज्ञातः प्रविश्य नगरम् शुभम् संविधास्यति कार्याणि सर्वाणि ससुहृद्गणः स्नातोऽयम् विविधैर्गन्धैरौषधैश्च यथाविधि अर्चयिष्यति माल्यैश्च रत्नैश्च त्वाम् विशेषतः इमाम् गिरिगुहाम् रम्यामभिगन्तुम् त्वमर्हसि कुरुष्व स्वामि सम्बन्धम् वानरान् सम्प्रहर्षय एवमुक्तो हनुमता राघवः परवीरः प्रत्युवाच हनूमन्तम् बुद्धिमान् वाक्यकोविदः 14 समाः सौम्यग्रामम् वा यदि वा पुरम् न प्रवेक्ष्यामि हनुमन् पितुर्निर्देशपालकः सुसमृद्धाम् गुहाम् दिव्याम् सुग्रीवो वानरर्षभः प्रविष्टो विधिवद्वीरः क्षिप्रम् राज्येऽभिषिच्यता एवमुक्त्वा हनूमन्तम् रामः सुग्रीवमब्रवीत् वृत्तज्ञो वृत्तसम्पन्नमुदारबलविक्रमम् इममप्यङ्गदम् वीरम् यौवराज्येऽभिषेचय ज्येष्ठस्य हि सुतो ज्येष्ठः सदृशो विक्रमेण च अङ्गदोऽयमदीनात्मा यौवराज्यस्य भाजनम् पूर्वोऽयम् वार्षिको मासः श्रावणः सलिलागमः प्रवृत्ताः सौम्य 4 मासा वार्षिकसंज्ञिताः नायमुद्योगसमयः प्रविशत्वम् पुरीम् शुभा अस्मिन् वत्स्याम्यहम् सौम्य पर्वते सह लक्ष्मणः इयम् गिरिगुहारम्या विशाला युक्तमारुता प्रभूतसलिला सौम्य प्रभूतकमलोत्पला कार्तिके समनुप्राप्ते त्वम् रावणवधेयता एष नः समयः सौम्य प्रविशत्वम् स्वमालयम् अभिषिञ्च स्वराज्ये च सुहृदः सम्प्रहर्षय इति रामाभ्यनुज्ञातः सुग्रीवो वानरर्षभः प्रविवेश पुरीम् रम्याम् किष्किन्धाम् वालिपालिताम् तम् वानरसहस्राणि प्रविष्टम् वानरेश्वरम् अभिवार्य प्रविष्टानि सर्वतः प्लवगेश्वरम् ततः प्रकृतयः सर्वा दृष्ट्वा हरिगणेश्वरम् प्रणम्य मूर्धा पतिता वसुधायाम् समाहिताः सुग्रीवः प्रकृतिः सर्वाः सम्भाष्योत्थाप्य वीर्यवान् भ्रातुरन्तः पुरम् सौम्यम् प्रविवेश महाबलः प्रविष्टम् भीमविक्रान्तम् सुग्रीवम् वानरर्षभम् अभ्यषिञ्चन्त सुहृदः सहस्राक्षमिवामराः तस्य पाण्डुरमाजह्रुच्छत्रम् हेम परिष्कृतम् शुक्ले च वालव्यजने हेमदण्डे यशस्करे तथा रत्नानि सर्वाणि सर्वबीजौषधानि च सक्षीराणाम् च वृक्षाणाम् प्ररोहान् कुसुमानि च शुक्लानि चैव वस्त्राणि श्वेतम् चैवानुलेपनम् सुगन्धीनि च माल्यानि स्थलजान्यम्बुजानि च चन्दनानि च दिव्यानि गन्धांश्च विविधान् बहून् अक्षतम् जातरूपम् च प्रियङ्गुम् मधुसर्पिषी दधि चर्म च वैयाघ्रम् परार्घ्ये चाप्युपानहौ समालम्भनमादाय गोरोचनम् मनःशिलाम् आजग्मुस्तत्र मुदिता वराः कन्याश्च 16 ततस्ते वानरश्रेष्ठमभिषेक्तुम् यथाविधि रत्नैर्वस्त्रैश्च भक्ष्यैश्च तोषयित्वा द्विजर्षभान् ततः कुशपरिस्तीर्णम् समिद्धम् जातवेदसम् मन्त्रपूतेन हविषा हुत्वा मन्त्रविदो जनाः ततो हेम प्रतिष्ठाने वरास्तरणसंवृते प्रासादशिखरे रम्ये चित्रमाल्योपशोभिते प्राङ्मुखम् विधिवन्मन्त्रैः स्थापयित्वा वरासने
नदीनदेभ्यः संहृत्य तीर्थेभ्यश्च समम् ततः आहृत्य च समुद्रेभ्यः सर्वेभ्यो वानरऋषभाः अपः कनककुम्भेषु निधाय विमलम् जलम् शुभैरऋषभशृङ्गैश्च कलशैश्चैव काञ्चनैः शास्त्रदृष्टेन विधिना महर्षिविहितेन च गजो गवाक्षो गवयः शरभो गन्धमादनः मैन्दश्च द्विविदश्चैव हनूमान् जाम्बवांस्तथा अभ्यषिञ्चत सुग्रीवम् प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षम् वसवो वासवम् यथा अभिषिक्ते तु सुग्रीवे सर्वे वानरपुङ्गवाः प्रचुक्रुषुर्महात्मानो हृष्टाः शतसहस्रशः रामस्य तु वचः कुर्वन् सुग्रीवो वानरेश्वरः अङ्गदम् सम्परिष्वज्य यौवराज्येभ्यषेचयत् अङ्गदे चाभिषिक्ते तु सानुक्रोशाः प्लवङ्गमाः साधु साध्विति सुग्रीवम् महात्मानो ह्यपूजयन् रामम् चैव महात्मानम् लक्ष्मणम् च पुनः पुनः प्रीताश्च तुष्टुवुः सर्वे तादृशे तत्र वर्तिनी हृष्टपुष्टजनाकीर्णा पताकाध्वजशोभिता बभूव नगरी रम्या किष्किन्धा गिरिगह्वरे निवेद्य रामाय तदा महात्मने महाभिषेकम् कपिवाहिनीपतिः रुमाञ्च भार्यामुपलभ्य वीर्यवानवापराज्यम् दृदशाधिपो यथा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 26 सर्गः।